नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलश्लोकेन आरम्भः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वती नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा रामपूर्वा संध्या प्रवर्तते। उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचया। कौसल्या सुप्रजा रामपूर्वा संध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नां सन्मनुष्य मनो यथा मानिषादप्रतिष्ठां तमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां स्थास्यन्ति गिरयः यावत् सरितश्च महीतले रामायणकथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावदूर्ध्वम् अधश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो ह्यग्निरग्निः प्रभुः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्तिक्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य केह्यगुणा देवी वने वाप्य तवा पुरे। अद्य द्वितीयसर्गं पठामः। गतवर्गे प्रथमसर्गं पठितवन्तः वयं। तर्हि अनुवर्तयामः तत्। यदा वयं दृष्टवन्तः गतवर्गे नारदस्य वचनं वयं दृष्टवन्तः किल। आदिकवेः वाल्मीकेः नारदं प्रति कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इति वयं पठितवन्तः गतवर्गे। तस्य उत्तररूपेण संक्षेपरामायणम् उक्तं नारदेन किल, तत् वयं पठितवन्तः। अग्रे इदानीं वाल्मीकि यदा तत् श्रुतवान् नारदस्य तमोत्तमं सारयुक्तं, तदनन्तरं किम् अभवत् इति वयं परिशीलयामः। तत्रैव वाल्मीकि कृत नारदपूजनं, पूजां कृत्वा आपृच्छति नारदः अपि। यदा स्वर्गं गच्छति स्म तदा आपृच्छति वाल्मीकिम्, इत्युक्ते अनुज्ञां प्राप्य गच्छति, निर्गच्छति ततः। ततः वाल्मीकेः तमसा तीरं, तमसा नदी अस्ति, जाह्नवी नद्याः पार्श्वे एव अस्ति तत्, नातिदूरं। तत्र तमसा नदीतीरम् आगच्छति वाल्मीकिः। तत्र क्रौञ्चमिथुनदर्शनं, क्रौञ्चपक्षियुगलं द्वयं मिथुनं काममोहितम् उभो क्रौञ्चद्वयमपि। मिथुनमध्यात् क्रौञ्चस्य व्याधेन हननं तद्दृष्ट्वा आदिकवेः वाल्मीकेः एकं श्लोकं स्वयं कारुण्यभावेन दुःखेन एकं श्लोकम् आगच्छति मुखात्। तत् आश्चर्यं प्राप्नोति सः। मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् इति श्लोकम् आगच्छति। छन्दोबद्धं भवति, छन्दोमया वचः प्रवृत्तिः भवति। ततः स्वशिष्येण भरद्वाजः शिष्यः पार्श्वे भवति। सशिष्येण भरद्वाजेन सः आश्रमं प्रत्यागमनम्, आश्रमं प्रति प्रत्यागमनं भवति। ततः तत्र साक्षात् ब्रह्मा आगच्छति। साक्षात् ब्रह्मा किं वदति इति एव अस्माकम् अद्य पाठः अस्ति।
रामचरितवर्णने तद् उपदेशश्च उपदेशमपि वदति राम तदेव अत्र बहु अत्र सौन्दर्यमस्ति मा निषाद प्रतिष्ठां तत्र एकं बहु प्रसिद्धं श्लोकमपि अस्ति अकर्दममिदं तीर्थं भरद्वाज निशामया इति अपि श्लोकमस्ति एतत् वयम् अद्य पठामः सर्वत्र सौन्दर्यमेव अस्ति वाल्मीकिरामायणे द्वितीयसर्गे अपि किम् अस्ति इति वयं परिशीलयामः तर्हि कश्चित् पठितुम् इच्छति प्रथमश्लोकम् अहं पठामि वा इच्छति चेत् भवन्तः पठन्तु नो चेत् अहं पठामि अस्तु अहमेव पठामि नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिं यथावत् पूजितस्तेन देवर्षिर्नारदस्तदा आपृच्छ्य एव अभ्यनुज्ञातः स जगाम विहायसम् गतसर्गे नारदस्य तद्वाक्यं नाम संक्षेपरामायणं यदुक्तं नारदेन तद्वाक्यं श्रुत्वा वाक्यविशारदः कः वाक्यविशारदः नारदस्य वाक्यं श्रुत्वा कः वाक्यविशारदः वाल्मीकिः महर्षि पूजयति धर्मात्मा सह वाल्मीकिः पूजयति कं पूजयति महामुनिं पूजयति महामुनिं नाम कः महामुनिः नारदः उत्तमं तर्हि श्रुत्वा किं श्रुत्वा वाल्मीकिः नारदं पूजयति वाक्यं श्रुत्वा उत्तमं नारदस्य तत् वाक्यं श्रुत्वा धर्मात्मा वाल्मीकिः वाक्यविशारदः पूजयामास स शिष्य महामुनिम् इदानीं यथावत् इत्युक्ते आदरेण यथाक्रमः नियतरूपेण नियतेन्द्रियेण भक्त्या यथावत् इत्युक्ते यत् करणीयं भवति यत् करणीयं भवति पूजा समये तत्तत् कृत्वा यथावत् पूजितः तेन देवर्षिः नारदः केन पूजितः वाल्मीकिना पूजितः किल यथावत् पूजितः तेन इत्युक्ते केन वाल्मीकिना उत्तमं यथावत् पूजितः तेन वाल्मीकिना देवर्षिः नारदः तदा आपृच्छ्य एव अभ्यनुज्ञातः अनुज्ञां प्राप्य स गच्छति आकाशम् इत्युक्ते विहायसम् इत्युक्ते स्वर्गलोकं यत्र नारदस्य निलयम् अस्ति किल स्वगृहं गच्छति सः आपृच्छ्य इत्युक्ते किं भवन्तः जानन्ति आपृच्छति इत्युक्ते भवन्तः जानन्ति अस्तु किञ्चित् वदामि तत्र यदा भवतां गृहेषु उत्सवः अस्ति चेत् अथवा उद्धर्षः इत्युक्ते पार्टी उद्धर्षः वा उत्सवः वा अस्ति चेत् मित्राणि बान्धवाः सर्वे आगच्छन्ति किल तदनन्तरम् उत्सवानन्तरं ते यदा तेषां स्वगृहं गच्छन्ति तदा यजमानी इत्युक्ते गृहस्य यजमानीं किं वदन्ति सामान्यतया किं वदन्ति धन्यवादाः गमनसमये इदानीम् अहं गच्छामि पुनः कदा मिलामि इति वदन्ति किल किञ्चित् पुनः सूचयामि कदा मिलामि एतत् सर्वं सम्भाषणम् अस्ति किल तत् सर्वमेव आपृच्छति इति अस्ति भावमत्र भावप्रकटनमस्ति किञ्चित् भावं भवति यावत् ते तिष्ठन्ति उत्सवे तावत् एतादृशभावं न भवति यदा निर्गच्छन्ति पृथक् ते गृहं प्रति निर्गच्छन्ति सर्वे अपि
तदा कानिचन वाक्यानि वदन्ति किल। तथैव नारदः अपि यदा निर्गच्छति वाल्मीकिं कानिचन वाक्यानि वदति किल। वाल्मीकिः अपि कानिचन वाक्यानि वदति किल। तादृश भावप्रकटनमेव आपृच्छति इति उत्तमपदमस्ति एतत्। भवन्तः अपि यदा यदा शक्यते तदा उपयोगं कर्तुं शक्नुवन्ति। अनुज्ञां प्राप्नोति, अनुजानाति, भवान् किं करोति, इदानीम् अहं गच्छामि वा इति वदन्ति केचन। भवन्तः किं वदन्ति, अनुज्ञां ददाति, अनुजानन्ति, आम् आम् निश्चयेन क्षेमं भवतु, मार्गे किञ्चित् सक्षेमं गच्छतु, सर्वं कुशलं भवतु इति वदन्ति किल। तदा किं भवति, अभ्यनुज्ञातं भवति। तदा यदा अभ्यनुज्ञातः भवति नारदः गमनसमये तदा गच्छति आकाशं प्रति। प्रथमम् आपृच्छति नारदः, कम् आपृच्छति, वाल्मीकिम् आपृच्छति। तदनन्तरं वाल्मीकिं किं करोति, अभ्यनुजानाति, अनुजानाति अभ्यनुजानाति इति द्वयमस्ति, अतः भावप्रकटनमस्ति द्वयम्। उत्तमपदद्वयम् एतत्, आपृच्छति अभ्यनुजानाति। अतः आपृच्छ्य एव अभ्यनुज्ञातः सः जगाम लिट् गच्छति, गच्छति पदस्य विहायसम् आकाशं गच्छति नारदः। अग्रे समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यात् त्वविदूरतः स तु तीरं समासाद्य तमसा याह मुनिः तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। एतत् बहु सुन्दरं श्लोकमस्ति एतत्, अकर्दममिदं तीर्थं भरद्वाज निशामया। कथमिति पश्यामः। समुहूर्तं गते तस्मिन् इत्युक्ते सति सप्तमी पद, सति सप्तमी विभक्ति इत्युक्ते यदा नारदः देवलोकं गच्छति तदा इति अर्थः। सति सप्तमी इत्युक्ते यदा तदा। गते नारदे तस्मिन्, यदा नारदः देवलोकं गच्छति, गते तस्मिन् नारदे देवलोकं स मुहूर्तं मुनिः तदा गच्छति, जगाम। तस्मिन्नेव मुहूर्तानन्तरं किञ्चित् कालानन्तरं यदा नारदः गच्छति तदनन्तरमेव कुत्र गच्छति वाल्मीकिः, तमसा नदीतीरं गच्छति। जगाम तमसा तीरम् इत्युक्ते तमसा नदीतीरं गच्छति। जाह्नव्याः तु अविदूरतः, जाह्नव्याः तु अविदूरतः, दूरतः इत्युक्ते बहु दूरम् अस्ति, अविदूरतः इत्युक्ते नातिदूरम्, इत्युक्ते जाह्नव्याः समीपमेव तमसा नदी भवति। So you see some tributaries, no, sometimes Ganga's tributaries also, it's like that, it is close by. Gacchati tamasa nadi tiram jahnavyah tu, jahnavyaastu aviduratah jahnavyastvaviduratah. Satu nama Valmikihi तीरं समासाद्य, समासाद्य इत्युक्ते समीपं प्राप्य इति अर्थः। तमसा नदीतीर समीपं प्राप्य, तत्र प्राप्य इत्युक्ते निकटं प्राप्य इति समासाद्य। तमसायाः इत्युक्ते तमसा नदी, नद्याः तीरं, तमसायाः तीरम् इत्युक्ते नद्याः तीरं, तमसा नदीतीरं समासाद्य इत्युक्ते तत्र समीपं, तीरसमीपं प्राप्य मुनिः तदा शिष्यम् आह, आह इत्युक्ते वदति स्म, ब्रू धातु आह इति अस्ति, ब्रवीति इति अस्ति, शिष्यं ब्रवीति। किम् आह, शिष्यं वदति किल, पार्श्वे स्थितं, कीदृशं शिष्यं वदति, पार्श्वे स्थितं शिष्यं, भरद्वाजः एव शिष्यः, वाल्मीकिः शिष्यः।
कदा वदति दृष्ट्वा तीर्थम् अकर्दमम्? तीर्थम् इत्युक्ते पुण्यजलं। तत् पुण्यजलं तमसा नद्याः पुण्यजलं तीर्थं पश्यति दृष्ट्वा किं वदति? कीदृशं तीर्थं तत्? अकर्दमम्। अकर्दमम् इत्युक्ते जानन्ति भवन्तः? न महोदय। अस्तु, किञ्चित् वदामि। इदानीं जलम् अस्ति, नदी प्रवाहः यदा भवति कदाचित् लघु लघु कुल्याः अपि भवन्ति। वर्षाकाले वर्षानन्तरं प्रवाहं भवति, जलप्रवाहं भवति। यत्र यत्र भूमौ जलं किञ्चित् निम्नप्रदेशेषु उच्चस्थलेभ्यः जलं निम्नप्रदेशम् आगत्य कुल्यरूपेण कुल्याः इव, नाम केनाल् कुल्याः इव जलं प्रवहति किल वर्षाकाले। परन्तु यदा वर्षः न भवति तदा जलं स्वच्छं भवति किल। परन्तु यदा वर्षाकालं भवति तदा जलं कथं भवति? मृत्तिका मिश्रितं भवति किल जलं। तदा वर्णः कथं भवति? जलस्य वर्णः यथा चायपानं भवति, काफीपानं भवति तथैव भवति किल। जलस्य वर्णं रूपं तथा भवति किल। तत् कर्दमम् इति उच्यते। यत्र स्वच्छता न भवति तत् कर्दमम् इति उच्यते। आङ्ग्लभाषायां टर्बिडिटी इति वदन्ति, तत् कर्दमम् इति भवति। परन्तु यदा वर्षः न भवति, वातावरणं प्रशान्तः भवति, आनन्ददायकं भवति, पक्षिणः विहरन्ति, कूजन्ति, कोयिलः गायति, तदा किं भवति? जलम् अकर्दमं भवति किल, स्वच्छं भवति जलम्। इत्युक्ते जलस्य अधः भागे यत्र अश्म भवति अथवा स्टोन् भवति, किमपि अधभागे यत् भवति तत् स्पष्टं दृश्यते अपि किल। तत् अकर्दमम् इति उच्यते। स्पष्टम्? अकर्दमम्। धन्यवादः। इदानीं किं भवति? यदा अकर्दमम् इदं जलम् इत्युक्ते तीर्थं पुण्यजलं तमसा नदी तीरे पुण्यजलं पश्यति, तत् आश्चर्यं भवति किल। हे भरद्वाज, हे शिष्य, निशामय। निशामय इत्युक्ते अनेके अर्थाः सन्ति। एकम् अर्थः अस्ति पश्यतु इति, एकः अर्थः अस्ति। परन्तु इदानीं भवन्तः किं कुर्वन्ति? रामायणपठनं निशामयन्ति भवन्तः सर्वे। इत्युक्ते श्रुत्वा, श्रवणं शृण्वन्ति भवन्तः। श्रवणमपि निशामयमेव, दर्शनमपि निशामयति एव। निशाम्यति, निशाम्यति इत्युक्ते पश्यति वा शृणोति वा, इन्द्रियैः यत् आस्वादनं भवति, अब्सार्प्शन् इति वयं वदामः किल। यत् यत् सुन्दरं भवति तत् वयं अब्सार्प्शन्, रामायणकथा अपि बहु सुन्दरम् अस्ति। तद् वयं किं कुर्मः? पश्यामि वा शृणोमि वा सर्वं विस्मरामः, केवलम् अब्सार्प्शन् एव भवति तत्र। तदेव निशामय। वेरी ब्यूटिफुल् वर्ड्, निशाम्यति, निशामय इति अस्ति। अत्र किं वदति? अकर्दममिदं तीर्थं भरद्वाज निशामय इत्युक्ते पश्यतु इति अर्थः। पश्यति इत्युक्ते तत् आश्चर्यं, तत् तादृश स्वच्छजलं यत्र भवति। मुख्यतया ऋषीणां ये इन्द्रियनिग्रहं कृत्वा मनः अपि शुद्धं भवति, तेषां यत्र यत्र शुद्धजलं भवति तत्र तत्र ते आनन्दं प्राप्नोति, न वा? तदेव अत्र अस्ति। पुनः किं वदति? अकर्दममिदं तीर्थं हे भरद्वाज निशामय रमणीयं। रमणीयम् इत्युक्ते अतिमनोहरम्, अतिसुन्दरम् एतत्। तत् सौन्दर्यमेव वयं चर्चाम् इदानीं कृतवन्तः। प्रसन्नाम्बु, मनः चित्तं सर्वं प्रसन्नं कारयति, आनन्दं कारयति किल।
अम्बु इत्युक्ते जलम्। अत्र जलं, नद्याः जलं रमणीयम् अस्ति, प्रसन्नाम्बु, प्रसादयति मनः चित्तं सर्वं, बुद्धिं प्रसादयति। कथं प्रसादयति इति अत्र आश्चर्यं पश्यतु, वाल्मीकि कथं वदति। एतत् जलं कथम् अस्मान् आनन्दं करोति चेत्, यदा यदा वयं सन्मनुष्यं पश्यामः तदा तदा मनः अपि आह्लादं प्राप्नुमः किल। यदि वयं कदाचित् सत् पुरुषं पश्यामः इत्युक्ते सन्मनुष्यः मनः भवति किल। सन्मनुष्यस्य सत्पुरुषस्य मनः कथं भवति, यत्र कुत्रापि दोषः न भवति किल, दोषविरहितः भवति किल। तत् श्लोकम् एतत् आश्चर्यम् अस्ति। इत्युक्ते सन्मनुष्य मनः कथं भवति इति अपि श्लोके वर्णनमस्ति। तत् सौन्दर्यम् अत्र। यथा सन्मनुष्य मनः भवति तथा अकर्दममिदं तीर्थं भरद्वाजनिशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। सन्मनुष्य मनः अपि प्रसादं कारयति। इत्युक्ते किम् अत्र, अहं नद्याः जले अहम् इदानीम् अवगाहे इत्युक्ते तत्र मग्नाः भवामि, अत्र मग्नं भवामि, मग्नः भवामि तत्र। स्वयं स्वशरीरं स्व आत्मानं बुद्धिं सर्वं निमज्जयामि इति तत्र भावः अस्ति। पुनः एतत् सर्वं बहु सुन्दरश्लोकं। किमर्थम् इत्युक्ते अत्र सन्मनुष्य मनः अस्माकम् अन्तरात्मा एव, अस्माकम् अन्तरात्मा एव। अत्यन्तं रामः अपि अस्ति अत्र अर्थः, रामचरितम् अपि अस्ति। बहवः अर्थाः सन्ति अस्मिन् श्लोके। यत्र यत्र श्रीरामः भवति तत्र तत्र सन्मनुष्य मनो यथा भवति तथा भवति। इदानीं रामायणपठने भवन्तः गच्छन्ति, यदा नद्याः तीरे स्नानं कुर्वन्ति तथैव रामायणपठने भवन्तः सर्वे अपि गच्छन्ति। अतः तत्र आनन्दमस्ति, रमणीयमस्ति, चित्तं प्रसादयति इति श्लोकस्य अर्थः। पुनः तत्र शुद्धमपि। अतः भवन्तः सर्वे अपि एतत् पश्यन्तु। अत्र अग्रे वदति, न्यस्यतां कलशः तात दीयतां वल्कलं मम इदमेव अवगाहिष्ये तमसा तीर्थमुत्तमम्। अवगाहिष्ये इत्युक्ते तत्र अवगाहे, अवगाहते, अवगाहेते, अवगाहन्ते इत्युक्ते जले स्नानात् पूर्वं जलस्य अवगाहनं भवति किल, स्नानार्थं। ततः यत्र यत्र पुण्यतीर्थं पुण्यजलं भवति तत्र पवित्रमहं स्वस्य पावनं पवित्रं तत् स्वस्य कर्तुमिच्छामि इति। न्यस्यतां कलशः इत्युक्ते स्थाप्यतां, कलशः तत्र स्थापयतु। मम वल्कलम् इत्युक्ते उत्तरीयं वस्त्रं, नारचीरं वस्त्रं दीयतां, ददातु। किमर्थमिति चेत् अहम् इदानीमेव पुण्यतीर्थमेतत् अवगाहिष्ये इति वदति। एवम् अत्र बहवः अर्थाः सन्ति। बहु सुन्दरमस्ति एतत् श्लोकम्। अतः भवन्तः सर्वे कृपया एतत् वदन्तु, केवलम् एतत् वाक्यं वदन्तु। अकर्दममिदं तीर्थं भरद्वाज निशामय। परमम् इदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। सम्यक्। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा। अति सुन्दरं श्लोकं तत्। न्यस्यतां कलशः तात दीयतां वल्कलं मम इदमेव अवगाहिष्ये तमसा तीर्थम् उत्तमम्। अत्युत्तमम् एतत् पुण्यतीर्थं पुण्यजलं
एवमुक्तः भरद्वाजः वाल्मीकिना महात्मना भरद्वाजः एवमुक्तः किं करोति प्रायच्छते प्रयच्छते प्रयच्छते एव भूतकालरूपं प्रायच्छत लङ्लकारः भूतकालं प्रायच्छत प्रायच्छते वर्तमानकालः लट् मुनेः तस्य वल्कलं मुनेः वल्कलं ददाति प्रयच्छते इत्युक्ते ददाति नियत गुरोः नियतः इत्युक्ते गुरोः नियतेन्द्रियेण भक्तिभावम् अस्ति तस्य नियतः इत्युक्ते यत्र गुरुवाक्येषु आचरणेषु नियन्त्रणं भवति भक्तिभावं भवति इन्द्रिय निग्रहेण भक्तिभावं शिष्यस्य भवति किल तत्सर्वं नियतः गुरोः सः भरद्वाजः किं कृतवान् कलशं तत्र स्थापयति मुनेः वल्कलमपि ददाति सः वाल्मीकि किं करोति शिष्यहस्तात् आदाय आदाय इत्युक्ते स्वीकृत्य शिष्यहस्तात् आदाय वल्कलम् इत्युक्ते वस्त्रं नारचीरवस्त्रं सः वाल्मीकिः अपि नियतेन्द्रियः इन्द्रियनिग्रहः भवति तेषां इत्युक्ते शुद्धमनस्कः इति नियतेन्द्रियः अत्रापि नियतो गुरुः इत्युक्ते शुद्धमनस्कः एव किं करोति वाल्मीकिः तत् स्वीकृत्य सः वाल्मीकिः शिष्यहस्तात् कस्मात् स्वीकरोति वल्कलं शिष्यहस्तात् आदाय वल्कलं नियतेन्द्रियः विचरति पश्यन् विपुलं वनं तत् सुन्दरं वनम् अत्र वर्तते किल पश्यन् तत् सर्वतः विपुलम् इत्युक्ते विशालं विचरति पदस्य लिट् लकारः विचचार पश्यन् तत् सर्वतः विपुलं वनं विचरति तत् स्वीकृत्य यदा नदीं प्रति गच्छति तदा वनम् एकवारं पश्यति सर्वतः ओहो अति सुन्दरम् एतत् वनं सर्वं विशालमपि अस्ति विपुलमपि अस्ति इति पश्यति तस्य अभ्यासे इत्युक्ते समीपे एव नातिदूरम् तस्य अभ्यासे मिथुनं चरन्तम् अनपायिनं ददर्श भगवान् वाल्मीकिः तत्र क्रौञ्चयोः चारुनिस्वनम् यत्र क्रौञ्चयोः इत्युक्ते उभयोः मिथुनम् इत्युक्ते युगलं यथा पुमान् खगः स्त्री पक्षिणी अपि उभयमपि काममोहितं भवन्ति यदा क्रीडन्ति यदा तदा मिथुनं चरन्तम् अनपायिनम् इत्युक्ते किमपि भयं न भवति यथा सन्तोषं भवति तथा अनपायिनं यथा निर्मुक्तमनः तथा अनपायिनम् इत्युक्ते कापि चिन्ता नास्ति यथा भवति तथा चरन्तं तथा मिथुनं चरन्तं तदा किं भवति चारु निस्वनं भवति सुन्दर ध्वनिः भवति किल क्रौञ्चयोः क्रीडसमये किं भवति ध्वनिः अपि सौन्दर्यं भवति किल चारु निस्वनं चारु इत्युक्ते सौन्दर्यं निस्वनम् इत्युक्ते ध्वनिः त्वयोः ध्वनिः अपि अति सुन्दरं श्रूयते तत् पश्यति भगवान् वाल्मीकिः तस्य समीपे तस्य अभ्यासे तु मिथुनं चरन्तम् अनपायिनं ददर्श भगवान् तत्र क्रौञ्चयोः चारुनिस्वनम् तस्मात् मिथुनात् युगलात् इत्युक्ते उभयमपि आलिङ्गनम् इत्यादिकम् एकमेव भवति इदानीं परन्तु तस्मात् मिथुनात् एकं पुमांसं पुमान् इत्युक्ते पुमान् खगः तं पुमांसं पापनिश्चयः पापबुद्धि कर्तुं
सः निषादः आगच्छति किल, निषादः हण्टर् किं करोति, जघान, जघान इत्युक्ते वधं मरणं यथा भवति तथा वैरनिलयः, वैरनिलयः निषादः इत्युक्ते वैरमेव तस्य क्रूरभावमेव, क्रूरभावमेव वैरमेव तस्य निलयः किल निषादस्य। अतः सः किं करोति, वैरनिलयः निषादः किं करोति, जघान इत्युक्ते हन्ति, हननं करोति एकं पक्षिणं, तस्य किमपि अस्त्रं भवति, किमपि बाणं भवति वा, केनचित् पश्यतः इत्युक्ते वाल्मीकेः पश्यतः, तस्य पश्यतः, वाल्मीकि पश्यन् अस्ति, शत्रन्त प्रयोगः, पश्यन् वाल्मीकिः, वाल्मीकेः पश्यतः इति अस्ति। पश्यन् शब्दस्य षष्ठी विभक्ति पश्यतः। तदा अति दुःखम् अनुभवति वाल्मीकिः। तं शोणितपरीताङ्गं चेष्टमानं महीतले, भार्या तु निहतं दृष्ट्वा रुराव करुणां गिरम्। तं यदा पुमांसं खगं क्रौञ्चं, क्रौञ्चः महीतले भूतले पतति, यदा भूतले पतति क्रौञ्चः, क्रौञ्ची रुराव करुणां गिरं, रोदनं करोति। महीतले यदा क्रौञ्चः पतति तदा किं करोति, महीतले क्रौञ्चः चेष्टते इत्युक्ते शरीरम् अधस्ततः पतति किल, तदानीं किं भवति, शोणितं, शोणितम् इत्युक्ते रक्तं, यत् शरीरे रक्तं प्रवहति तत् परीताङ्गम्, अङ्गम् इत्युक्ते शरीरं सर्वमपि, परितः सर्वं शरीरमपि रक्तेन सिक्तं भवति। शोणितपरीताङ्गम्, अङ्गम् इत्युक्ते सर्वं शरीरमपि रक्तेन सर्वं व्याप्नोति। चेष्टमानं, प्राणवियोगं यदा भवति भूतले तदा चेष्टते किल, प्राणं यदा गच्छति तदा चेष्टते किल, तत् अतीव दुःखकरं भवति वाल्मीकिः तद् दृष्ट्वा। पुनः भार्या अपि निहतम् इत्युक्ते मारितं, निहतम् इत्युक्ते मारितं क्रौञ्चं दृष्ट्वा अतीव करुणां गिरां, करुणां गिरां इत्युक्ते कारुण्यम् अतीव रुराव, एकं शब्दं करोति। तत् शब्दं श्रुत्वा वाल्मीकिः अपि अतीव दुःखं भवति। वियुक्ता पतिना तेन द्विजेन सहचारिणा, पूर्वं सहचारी आसीत्, मित्रम् आसीत् पूर्वम्, इदानीं तेन क्रौञ्चेन, द्विजः इत्युक्ते पक्षी, तेन द्विजेन वियुक्ता, वियुक्ता इत्युक्ते वियोगः प्राप्तः, पतिना वियुक्ता वियोगः प्राप्तः, ताम्रशीर्षेण मत्तेन, पूर्वं तस्य शीर्षम् इत्युक्ते मयूरस्यापि शीर्षं भवति किल उपरि, क्रौञ्चपक्षिणः अपि किञ्चित् शीर्षं भवति, सुन्दरं किञ्चित् शीर्षं भवति, ताम्रवर्णः भवति इत्युक्ते रेड् कलर्, somewhat reddish, that bird will have some, just like peacock has thing on its head. ताम्रशीर्षेण मत्तेन, कथं मत्तेन इत्युक्ते किं, काममोहेन मत्तेन भवति किल, इदानीं तु पत्रिणा सह, पत्रिणा सहितेन, पत्रिणा इत्युक्ते सुन्दर फेदर्स् इति अपि अस्ति अर्थः, सहितेन त्वयि, तद्दृष्ट्वा तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं, निषादेन मारितं, निपातितम् इत्युक्ते भूमौ पातितं, तथाविधं पक्षिणं दृष्ट्वा, द्विजः इत्युक्ते पक्षी, अत्र द्विजः इत्युक्ते अनेक अर्थाः सन्ति, ब्राह्मणः अपि अस्ति, पक्षी अपि अस्ति, अत्र द्विजः खगः क्रौञ्चः, तथाविधं क्रौञ्चं दृष्ट्वा, क्रौञ्चः, क्रौञ्ची क्रौञ्चं पश्यति, तथाविधं, कथं विधं,
यथा शोणितपरिताङ्गं चेष्टमानं भूतले पतति इति तथाविधं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेः इत्युक्ते वाल्मीकेः धर्मात्मनः धर्मात्मनः तस्य वाल्मीकेः ऋषेः धर्मात्मनः कारुण्यं सम्पद्यते अतीव कारुण्यम् आगच्छति करुणाभावम् आगच्छति अतीव मनसि सम्पूर्ण परिप्लुतं भवति कारुण्यं ततः करुणवेदित्वात् करुणभावं सम्पूर्ण हृदयं तथा भूत्वा किं वदति अधर्मः अयम् इति वदति एषः अधर्मः इति वदति अधर्मोऽयम् इति द्विजः निशाम्य रुदतीं क्रौञ्चीम् इदं वचनम् अब्रवीत् रुदतीं क्रौञ्चीं पश्यति निशाम्य इत्युक्ते दृष्ट्वा रुदतीं क्रौञ्चीं दृष्ट्वा किं वदति वाल्मीकिः इदं वचनम् अब्रवीत् इतदपि बहु प्रसिद्धं श्लोकम् मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् इति वदति भवन्तः सर्वे वदन्ति एतत् श्लोकं कृपया मा निषाद प्रतिष्ठां त्वम् स्वगमः अगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् इति उक्त्वा अग्रे एतत् वाक्यं कथमस्ति चेत् यदा वयं चलनचित्र पश्यामः पुनः गृहम् आगच्छामः कदाचित् किं भवति एकं गीतं भवति बहु सुन्दरं गीतं गानम् अस्ति चेत् चलनचित्रे वयं सर्वदा स्मरामः किल गृहम् आगत्य अपि तादृशम् अस्ति एतत् सुन्दरं गीतम् अस्ति एतत् अहं गातुं न शक्नोमि परन्तु वाल्मीकि शिष्याः गायन्ति एतत् गीतं गायन्ति एतत् ते उत्तमरीत्या गीतं गायन्ति मम स्वरं सम्यक् नास्ति मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम् अनन्तरं तस्य इत्थं ब्रुवतः चिन्ता बभूव हृदि वीक्षतः शोकार्तेन अस्य शकुनेः किमिदं व्याहृतं मया तस्य इत्थम् एवं ब्रुवतः वदतः इत्युक्ते तस्य ब्रुवन् शतनन्तप्रयोग वदन् वदतः षष्ठी विभक्ति तस्य ब्रुवतः इत्थम् इत्युक्ते एवं प्रकारं चिन्ता भवति हृदि वीक्षतः यदा पश्यति वीक्षन् अस्ति किल वीक्षतः वीक्षन् वीक्षतः षष्ठी विभक्ति तस्य वीक्षतः हृदि चिन्ता भवति बभूव लिट् भवति पदस्य चिन्ता भवति किं चिन्ता भवति का चिन्ता शोक इत्युक्ते दुःख आर्तेन शोक दुःख आर्तेन अस्य इत्युक्ते अस्य खगस्य क्रौञ्चस्य शकुनेः इत्युक्ते अपि पक्षी क्षम्यतां पक्षी किमिदं व्याहृतं मया इति चिन्तयति इत्युक्ते अहं किम् उक्तवान् इदानीम् इति चिन्तयति किमिदं मया व्याहृतम् इत्युक्ते उक्तं मया किमिदम् उक्तम् इति चिन्तयति चिन्तयन् शतरन्तप्रयोग चिन्तयन् सः महाप्राज्ञः इत्युक्ते वाल्मीकिः महाप्राज्ञः चकार करोति पदस्य लिट् रूपं लिट् लकार करोति मतिमान् मतिं करोति इत्युक्ते चिन्तयति मतिमान् किल वाल्मीकिः
शिष्यं च एवम् अब्रवीत् वाक्यम् इदं वाक्यम् अब्रवीत् सः मुनिपुङ्गवः मुनीनां श्रेष्ठः वाल्मीकिः शिष्यं भरद्वाजं च एव अब्रवीत् वाक्यम् इदं किं वाक्यम् अब्रवीत् वाल्मीकिः पादबद्धः अक्षरसमः तन्त्रीलयसमन्वितः एतत् वाक्यं चत्वारि पादानि सन्ति इति आश्चर्यं प्राप्नोति अष्टाक्षर समाक्षरमस्ति किल अक्षरसमः अष्टाक्षर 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 भवति किल इत्युक्ते मा निषाद प्रतिष्ठां त्वम् अष्टाक्षर अगमः शाश्वती समाः अष्टाक्षराणि यत् क्रौञ्च मिथुनादेकम् अष्टाक्षराणि अवधीः काममोहितम् तदा कथम् आगच्छति मम मुखात् इति आश्चर्यं प्राप्नोति पुनः तन्त्रीलयसमन्वितः यदि वीणावादनं करोमि तदापि वाक्यमेतत् वीणावादनयुक्तमस्ति तन्त्रीलयसमन्वयमस्ति मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः इतिक्रौञ्चमिथुनादेकम् अवधीः काममोहितम् तत्र तन्त्रीलयं वीणावादनम् इत्यपि वदति चेत् भवति चेत् अपि वाद्यं भवति चेत् अपि तत्रापि अन्वयः अस्ति श्लोकस्य अन्वितः भवति इति आश्चर्यम् पादबद्धः अक्षरसमः तन्त्रीलयसमन्वितः शोकार्तस्य मम मम इत्युक्ते कस्य दुःखार्तस्य इत्युक्ते शोकेन परिप्लुतः अस्मि अहम् इति अर्थः तादृशं दृश्यं दृष्ट्वा शोकेन अहं मग्नः शोकेन आर्तस्य मम प्रवृत्तः श्लोकः तदा श्लोकः उक्तः मया प्रवृत्तः एवं एतत् यत् वाक्यमस्ति तस्य नाम श्लोकः इति वदति श्लोकः भवतु नान्यथा इति वदति निश्चयेन एतत् एषः श्लोकः इति वदति So the definition of shloka has come from Ramayana. That is what is the rahasyam here. After Ramayana only shlokas have come into existence. Iti arthas. So clear, no? So this discussion is the definition of shloka. They're defining what shloka is. But before this, there was no definition. Now we know this definition now. But at that time, they were contemplating what is this sentence? What is this sentence? So now the definition of shloka is like this. Padabaddaha aksharasamah tantrilaya samanvitaha iti asti. Bhavam api bhavati tatra. Kimapi. Yatra tu shokartha bhavah asti. Nanyatha shishyah kim vadati. Shishyastu tasya bravato munehe vakyam anuttamam. Anuttam vakyam shrutva प्रतिगृह्णाति सन्तुष्टः तस्य तुष्टः अभवत् मुनिः शिष्टः अपि अंगीकरोति शिष्यः अपि अंगीकरोति हाँ प्रतिगृह्णाति हाँ सन्तुष्टः अस्मि श्रुत्वा एतत् वाक्यम् इति शिष्यः अपि गायति तत् वाक्यं सन्तोषेण तुष्टः अभवत् मुनिः मुनिः अपि सन्तोषः भवति इति अर्थः शिष्यः अपि आश्चर्यं प्रतिगृह्णाति इति श्रुत्वा मुनिः अपि सन्तोषः भवति सः वाल्मीकिः अभिषेकं ततः कृत्वा इदानीं कुत्र गच्छन् अस्ति वाल्मीकिः अकर्दममिदं तीर्थं मध्ये वनं पश्यति किल तत्र किञ्चित् मनः सर्वं तस्य तत्रैव अवधानं भवति न विस्मरति एव तत् दृश्यं तत्रैव अवधानं भवति तथा कृत्वा तीर्थे अभिषेकम् इत्युक्ते स्नानं कृत्वा तस्मिन् यथाविधि तमेव चिन्तयन् अर्थं चिन्तयन् इत्युक्ते तदेव कथम् एतत् दुःखकरं वियोगं क्रौञ्ची
क्रौञ्च्याः कथम् एतत् वियोगम् इति चिन्तयन् अर्थम् उपावर्तते उपावर्तत इत्युक्ते उपवर्तते मुनिः इत्युक्ते पुनः आश्रमं प्रति विनिवर्तते इति अर्थः अस्ति। निवर्तते विनिवर्तते उपावर्तते इति अस्ति। मुनिः भरद्वाजः ततः शिष्यः विनीतः श्रुतवान् गुरोः विनीतः भक्तिभावं कलशं पूर्णम् आदाय पूर्णं कृत्वा स्वीकृत्य कलशं पृष्ठतः अनुगच्छति स्म। अनुगच्छति लिट्लकारः अनुजगामः स प्रविश्य आश्रमपदम् इदानीम् आश्रमं गच्छतः स प्रविश्य आश्रमपदं शिष्येन सह धर्मवित् उपविष्टः वाल्मीकिः धर्मवित् इत्युक्ते सामान्यपदं नास्ति। यः धर्मं जानाति सः धर्मवित्। कथाः पुण्याः अन्याः बह्व्यः करोति चकार करोति ध्यानमास्थितः कथाः उत्तमकथाः सः करोति। तदानीं कः आगच्छति पश्यन्तु। इदानीम् आगच्छति आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः एव आगच्छति। तदा चतुर्मुखः महातेजा द्रष्टुं तं वाल्मीकिं मुनिपुङ्गवम्। चतुर्मुखः महातेजा वाल्मीकिं द्रष्टुं तं मुनिपुङ्गवम् आगच्छति। तत् आश्चर्यं किल तत्। अथ इत्युक्ते सो देन् वाट् हेपेन्। दिस् इस् ब्यूटिफुल् वर्ड्। अथ वाल्मीकिः अथ तं दृष्ट्वा सहसा उत्थाय, सहसा इत्युक्ते झटिति, उत्थाय इत्युक्ते उत्तिष्ठति, उत्थाय वाक्यतः वाक् संयमनं भवति। किमपि न वदन्ति ते। यत् भक्त्या वक्तव्यं वाक् किमपि वक्तुं न शक्यते। केवलं प्राञ्जलिः, भक्ति एव अत्र आगच्छति। प्राञ्जलिः प्रयतः इत्युक्ते इन्द्रियनिग्रहः, मनोनिग्रहः, प्रयतः, भक्तिः सर्वं प्रयतः भूत्वा तिष्ठति। तिष्ठति शब्दस्य लिट् लकार तस्थौ परमविस्मितः आश्चर्येण देवदर्शनेन आश्चर्यं परमविस्मितः सः तत्रैव तिष्ठति। स्थित्वा किं करोति? पूजयति तं देवं। पूजयामास तं देवं। कथं? पाद्यम् अर्घ्यम् आसनं वन्दनं किल। तैः पूजां करोति किल। पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवत् च एनं पृष्ट्वा च एव निरामयं। यदा अतिथिः आगच्छति तदा किं पृच्छामः? कुशलं, निरामयं, सन्तोषः सर्वं पृच्छामः किल। पृष्ट्वा चैव निरामयं विधिवत् यथा अतिथिपूजां करोति कुर्मः वयं तथैव। प्रणम्य विधिवत् चैनं पृष्ट्वा चैव निरामयम्। Atha is a beautiful word. So then what happened? All that is encapsulated, that bhavam is encapsulated in atha. Atha upavishya bhagavan asane paramarchite paramapujitam asanamekam karoti kila Valmikihi. Tasmin paramarchite asane bhagavan upavishya tasmai Valmikaye rushaye api asanamekam sandishati. संदिदेश आसनं ततः सः उपविश्य एकम् आसनं संदिशति। संदिशति इत्युक्ते निर्दिशति। तत्र अत्र उपविशतु इति तथा संज्ञां करोति। संदिदेश आसनं ततः ब्रह्मणा समनुज्ञातः सोऽपि उपाविशत् आसने। यदा ब्रह्मणा साक्षात् ब्रह्म अनुजानाति तेन देवेन ब्रह्मणा समनुज्ञातः, सम्यक् अनुज्ञातः सः वाल्मीकिः अपि उपविशति।
उपविशति पदस्य लङ् लकारः उपाविशत्, उपाविशत्, आस् उप प्लस् अविशत्, उपाविशत्। आसने, यदा आसने उपविष्टति तदा उपविष्टे तस्मिन् तदा साक्षात् लोकपितामहे, यदा पितामहः उपविशति तदा एव सः अपि उपविशति इति अर्थः अस्ति। इत्युक्ते उपविष्टे तदा तस्मिन् साक्षात् लोकपितामहे, यदा सः उपविशति तदा एव एषः अपि उपविशति। तद्गतेन एव मनसा, परन्तु मनः कुत्र अस्ति वाल्मीकेः? तद्गतेन एव मनसा इत्युक्ते क्रौञ्चः क्रौञ्ची, क्रौञ्ची मिथुनं तदेव, तत्रैव मनः तत्र भवति तस्य, इदानीमपि वाल्मीकेः। तद्गतेन एव मनसा वाल्मीकिः ध्यानमास्थितः, पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना इत्युक्ते निषादेन, पापात्मना कृतं कष्टम् अति दुःखकरं तत्, वैरग्रहणबुद्धिना, वैरमेव तत्र तादृशबुद्धिना कृतं, यत् तादृशं चारुरवं क्रौञ्चं हन्यात् अकारणात्, अकारणात् यत् तादृशं सुन्दररवं, सुन्दरध्वनि करोति यः क्रौञ्चः, कथं सः हन्यात्, कथं सः मारयति इति आश्चर्यम्। यत् तादृशं चारुरवं क्रौञ्चं हन्यात् अकारणात्, अकारणात् तत्र अनावश्यकं कार्यं किमर्थं करोति, तत्र किं कारणम् इति आश्चर्यम्। अकारणात् शोचन्नेव इत्युक्ते दुःखम् अनुभवन् एव पुनः क्रौञ्चीम् उपश्लोकम् इमं जगौ। गायति पदम् अस्ति किल, गायति इति क्रियापदम् अस्ति किल, तत्र धातुः अस्ति, गै धातुः अस्ति, गै धातुः एव गायति इति रूपं भवति। गायति वर्तमानकाल लट्, तत्रैव जगौ इत्युक्ते लिट् लकाररूपमेव, गायति क्रियापदस्य एव जगौ इति अस्ति। जगुः इति गायन्ति इति बहुवचनं, जगौ इत्युक्ते गायति सः, कः? वाल्मीकिः। शोचन्नेव, शोचं कुर्वन्नेव, मा निषादप्रतिष्ठान्तमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् इति गायति। उपश्लोकम्, एतत् उपश्लोकम् इमं जगौ, तत्र पुनः गायति, यत्र ब्रह्मा अस्ति तत्र। पुनः अन्तर्गतमना भूत्वा शोकपरायणः, इदानीमपि शोकेन पूर्णः भवति वाल्मीकिः, शोकपरायणः भवति वाल्मीकिः। तमुवाच ततो ब्रह्मा, तदा ब्रह्मा प्रहसन् किञ्चित् हास्यं कृत्वा मुनिपुङ्गवं वदति। तमुवाच ततो ब्रह्मा प्रहसन् मुनिपुङ्गवं किं वदति? श्लोकः एव तु अयम् इति वदति। श्लोकः एव तु अयं बद्धः, नात्र कार्यविचारणा, नात्र संशयः, नात्र कार्यविचारणा, तत्र चिन्ता न कार्या, एषः श्लोकः एव इति वदति ब्रह्मा। So this is how the definition of shloka has come. Shlokah eva tu ayam shlokah baddha natra karya vicharana. In some books it is said as tvaya. Shlokah eva. No. Shlokah eva. Tvaya baddha natra karya vicharana. Idat shlokam. Shloka eva tvaya baddha. In some books it is like that. Shloka has something wrong here, like this. This word is not very clear here.
श्लोकः एव त्वया बद्धः नात्र कार्य विचरण. Anyway, we know the जानीमः वयं भावं जानीमः. मच्छन्दात् एव ते ब्रह्मन् प्रवृत्ता इयं सरस्वती. एतादृश कवित्वं सरस्वती प्रभावं कथम् आगच्छति इत्युक्ते मच्छन्दादेव इत्युक्ते मम इच्छा आसीत् तस्मात् कारणादेव भवतः मुखात् एवम् आगच्छति इति वदति. इत्युक्ते ब्रह्मा यदा तस्य इच्छा प्रकारेण एव भवति किल. सर्वं ब्रह्मदेवस्य इच्छा प्रकारेण भवति इति कारणात् मच्छन्दात् एव ते ब्रह्मन्, हे ब्रह्मन्, हे वाल्मीके, प्रवृत्ता इयं सरस्वती. एतत् कवित्वं प्रवृत्तम् इति वदति. इदानीं किं वदति ब्रह्मा? रामस्य चरितं कृत्स्नं कुरु त्वं ऋषिसत्तमा, धर्मात्मनः भगवतः लोके रामस्य धीमतः इति वदति. भवान् श्लोकं रचयितुं प्रभवति, अतः रामस्य चरितं संपूर्णं, कृत्स्नम् इत्युक्ते संपूर्णं, रामस्य चरितं कृत्स्नं करोतु त्वं हे ऋषिसत्तमा, धर्मात्मनः भगवतः रामस्य लोके धीमतः, धीमान् रामः किल, तस्य धीमतः वृत्तं कथय. वृत्तम् इत्युक्ते कथा, कथां कथय. धीरस्य यथा ते नारदात् श्रुतं, नारदात् श्रुतं, यथा श्रुतं तथा कथयतु. रहस्यं च प्रकाशं च रहस्यं च प्रकाशं च यत् वृत्तं तस्य धीमतः. इदानीं यत् रहस्यं, यत् यत् कथा भवति, यत् यत् प्रकाशं भवति, तत् सर्वं यत् वृत्तं तत् सर्वं धीमतः रामस्य, सः सौमित्रेः इत्युक्ते सः लक्ष्मणः इत्युक्ते रामः एव किल. सः सौमित्रेः राक्षसानां च सर्वशः वैदेह्याश्च एव यत् वृत्तं प्रकाशं वा यदि वा रहसि, रहः इत्युक्ते रहस्यं वा, यत् यत् कथा आसीत् तच्चापि सर्वं यत् यत् अविदितम् अस्ति, इदानीं यत् यत् भवान् न जानाति तत् सर्वं विदितं भवति, भविष्यति ते इति आशीर्वादं ददाति ब्रह्मा. इत्युक्ते इदानीं भवान् सर्वं न जानाति किल, रहस्यं किम् अभवत्, तत् सर्वम् इदानीं दिव्यदृष्टिना भवतः सर्वं विदितं ते भविष्यति इति ब्रह्मा आशीर्वचनं ददाति. अतः भवान् लिखतु, रामायणकथां लिखतु इति वदति. विदितं ते भविष्यति, न ते वाक्, whatever you say, न ते वाक् अनृता, कुत्रापि असत्यं न भवति. किमर्थम् असत्यं न भवति? भवान् सर्वं पश्यति इति कारणात्. काव्ये, रामायणकाव्ये काचिदपि अनृता न भवति, न भविष्यति. इत्युक्ते कुत्रापि असत्यं न कुत्रापि भविष्यति रामायणकथे इति वदति, रामायणकथायाम् इति वदति. अतः दिव्यदृष्टिना सर्वं भवान् पश्यति. न ते वाक् अनृता काव्ये काचिदत्र भविष्यति, कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम्. इदानीम् एतत् बहु स्थास्यन्ति गिरयः यावत् इति वदति. यावत् पर्वताः स्थास्यन्ति महीतले, सरितश्च नद्यश्च अपि यावत् कालं भूतले स्थास्यन्ति तावत् कालपर्यन्तं रामायणकथा लोकेषु सर्वदा प्रचरिष्यति एव इति वदति. पश्यतु, तस्य ब्रह्मवाक्यं पश्यतु. तदर्थमेव भवन्तः सर्वे शृण्वन्ति किल इदानीं.
नो चेत् किमर्थं शृण्वन्ति? तस्यैव तादृशवाक्यमस्ति तत्। यावत् जीवनं भवति मनुष्याणां, पर्वताः भवन्ति चेत्, नद्यः भवन्ति चेत् अस्माकमपि जीवनं भवति किल? यावत् वयं जीवामः तावत् रामायणकथा लोकेषु प्रचरिष्यति एव इति वदति। यावत् रामस्य च कथा त्वत्कृता प्रचरिष्यति, यावत् कालपर्यन्तं रामस्य च कथा त्वत्कृता प्रचरिष्यति, तावत् ऊर्ध्वम् अधश्च, इत्युक्ते ऊर्ध्वलोकेषु अधोलोकेषु त्वं मल्लोकेषु, मत् सर्वेषु मम लोकेषु भवान् त्वं निवत्स्यसि, इत्युक्ते शाश्वतं भवान् अपि निवत्स्यसि इति। कथामाध्यमेन वाल्मीकिः चिरञ्जीवी इति अर्थः अस्ति। यावत् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वमधश्च वाल्मीकिः अपि ब्रह्मलोकेषु निवत्स्यति इत्युक्त्वा भगवान् ब्रह्मा तत्रैव अन्तरधीयत, अन्तर्धानम् अदृश्यं तत्रैव अन्तरधीयत। ततः केवलम् इदानीं वाल्मीकिः अस्ति, सशिष्यः भवति। इदानीं शिष्येण सह भगवान् मुनिः विस्मयमाययौ। आहा, वंडर, विस्मयं नाम वंडर, विस्मयं प्राप्नोति। तस्य शिष्याः, आश्रम समीपे अनेके शिष्याः अपि भवन्ति किल, ते सर्वे अपि श्लोकमिमं जगुः। रिमेम्बर, जगौ इज गायति and jaguhu is gayanti, little akara rupam. लिखितवान् मात्र। अस्तु, सर्वे ते गायन्ति। किं गायन्ति? श्लोकमिमं पुनः। मा निषाद प्रतिष्ठां त्वमगम शाश्वती समाः। एकवारं वयमपि पठामः, भवन्तः अनुवदन्तु। अस्तु, मा निषाद प्रतिष्ठां त्वं, मा निषाद प्रतिष्ठां त्वम् अगम शाश्वती समाः। अगमः शाश्वती समाः। यत् क्रौञ्च मिथुनादेकम्, यत् क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्। अवधीः काममोहितम्। एतत् दुःखस्वरेण ते गायन्ति। वयं तु तादृशसुन्दरं गातुं न शक्नुमः, परन्तु एते शिष्याः दुःखस्वरेण यत् गायन्ति ते सर्वे जगुः श्लोकमिमं पुनः मुहुः मुहुः पुनः पुनः गायन्ति। कथं गायन्ति चेत् वयमपि when we go to a movie and come back, when we remember a beautiful song, it keeps on coming on our mind, no? Again and again. We cannot even stop it. It just keeps coming. So like that, they experience this. Sarve api shishyaha, that is how they experience this. Each person tells each other and they get wondered about this. And Veena, they have Tantri Layam, Veena, Vadyam and all those things. So they keep on playing this. Muhurmuhu priyamana, priyamanaha. They get so wondered and they love it. Priyamanaha, they are so engrossed and loving it so much. Priyamanaha, prahuhucha, brusha vismitaha. Vismitaha ityukte आश्चर्यं प्राप्तवन्तः। आश्चर्यं प्राप्य brusham ityukte atyantam vismitaha, wonder they had. Prahuhu, kim vadanti? Prahu ityukte vadanti, pravadanti. Kim vadanti? Samaksharaih chaturbihi padaihi gitaha maharshina. Maharshina Valmikina pada chatushtayam kila अनुष्टुप् छन्दः, पुनः अष्टाक्षर अक्षराणि भवन्ति किल, तत् समाक्षरैः चतुर्भिः यः पादैः गीतः महर्षिणा। सः किमर्थं श्लोकः इत्युक्ते अनुव्याहरणात् भूयः, भूयः भूयः अनुव्याहरणात् इत्युक्ते
अनुव्याहरणम् इत्युक्ते वचनं, व्याहरति इत्युक्ते वदति, अनुव्याहरणम् इत्युक्ते अनुवदति. So whenever a Geetam is said again and again and again because of its beauty, it is called Anuvyaharanat Bhuyaha. Bhuyaha is again and again. That is the definition of Shlokaha. Atra Shlokaha api asti, atra asmin bhave, asmin shloke Shoka bhavaha api asti. Shimta. समाक्षरैः चतुर्भिः यः पादैः गीतः महर्षिणा सह अनुव्याहरणात् भूयः शोकः श्लोकत्वमागतः. So what is the definition of shlokatvam? Shloka bhavam, what is it? So they give the definition in Ramayana. So when you say, what did we study in second sarga? One of the important thing is akardamamidam tirtham bharadwaja nishamaya ramaniyam prasannambu sanmanushya mano yatha. That sanmanushya manaha, how does a great individual's mind and heart clarity, that clarity, akardamam, how it is beautiful, that is one we studied. Next is the definition of shloka, and then manishada pratishtam tumagama, that is a famous shloka. Unfortunately, we cannot sing so beautifully as it was sung in olden days because we don't know at least I don't know the ragam. Maybe some of you may know, but I don't know but whatever we can, we did. Samaksharaishchaturbihi pader gitaha marshina so anuvyaharanat bhuyah shokah shlokatvam agataha. Tasya buddhihi iyam jata maharshehe bhavitatmanaha. Idanim कीदृशी बुद्धिः जाता वाल्मीकेः भावितात्मनः. अहम् इदानीं कृत्स्नं रामायणं काव्यं ईदृशैः श्लोकैः करवाणि अहम्. करवाणि लोट् लकारः, करोमि शब्दस्य करवाणि अहम् इति वदति. कृत्स्नं रामायणं ईदृशैः श्लोकैः करोमि. एवं रामायणम् आगतम् इति अत्र. कथं रामायणम् आगतं श्लोकबद्धेन इति. परन्तु अत्र बहु सुन्दरमस्ति एतत् श्लोकं. पश्यन्तु. उदारवृत्तार्थपदैः मनोरमैः तदास्य उदारवृत्तार्थपदैर्मनोरमैस्तदा अस्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैः यशस्विनः यशस्करं काव्यमुदारदर्शनः तदुपगत समास संधियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वं भवन्तः शृण्वन्तु. किं शृण्वन्तु? वृत्तमेतत्, कथां शृण्वन्तु. कस्य कथा? रामस्य कथां शृण्वन्तु इति अस्ति अत्र श्लोकं. परन्तु अत्र पश्यन्तु, उदारवृत्तार्थपदैः चरितं, रघुवरचरितं इत्युक्ते सममधुर उपनत अर्थवाक्यबद्धं. कथम् अस्ति इत्युक्ते वृत्तार्थपदैः मनोरमैः अस्ति. इत्युक्ते उदारवृत्त इत्युक्ते उदारचरितं, रामस्य उदारचरितं, लक्ष्मणस्य सीतायाः उदारचरितं यत् अस्ति, तादृश उदारवृत्त अर्थ युक्तपदानि यत्र भवन्ति, तादृशपदानि उपयोगं कुर्मः चेत् एव अतीव उत्तमोत्तमं भवति. अतः उदारवृत्तार्थपदैः मनोरमैः मनः अपि हरति एतत् चरितं, पदानि, वाक्यानि, भावप्रकटनानि सर्वं मनोहरं भवति, सौन्दर्यमस्ति तत्र इति. तदा अस्य रामस्य चकार इत्युक्ते करोति, लिट् लकार.
कीर्तिमान् इत्युक्ते वाल्मीकिः। कथं करोति? समाक्षरैः इत्युक्ते अष्टाक्षर पादबद्धं। श्लोकशतैः इत्युक्ते बहवः श्लोकाः, शतैः श्लोकाः। यशस्विनः, यशस्करं। यशस्विनः इत्युक्ते रामः यशस्वी, रामस्य यशस्विनः यशस्करं। काव्यम् उदारदर्शनः इत्युक्ते वाल्मीकिः काव्यं करोति। चकार इत्युक्ते लिट्, वाल्मीकिः काव्यं लिखति इति। रामस्य इत्युक्ते यशस्विनः किं करोति? काव्यं, कीदृशं काव्यं? यशस्करं काव्यं, बहु प्रसिद्धं कार्यम्। उदारदर्शनः। तदुपगतसमाससन्धियोगः, सन्धियोगं। तदुपगत इत्युक्ते एतादृशम् उपगत, न केवलं तत् इति अर्थः। समाससन्धि उत्तमपदयुक्तमपि अस्ति तत्र। सममधुर उपनत इत्युक्ते प्रतिपादनं, लेखनं। सममधुर, मधुरमपि सममपि अर्थवाक्यबद्धम्, अर्थयुक्तमपि वाक्यं भवति। अतः रघुवरचरितं मुनिप्रणीतं दशशिरसश्च इत्युक्ते रावणस्य च वधं भवन्तः सर्वे शृण्वन्तु इति द्वितीय अध्यायस्य समापनम्। निशामयध्वम् इत्युक्ते जानन्ति किल भवन्तः? पश्यन्तु इत्यपि निशामयध्वमेव, शृण्वन्तु इत्यपि निशामयध्वम् इत्युक्ते दट् अब्सार्प्शन् आफ् दिस् रामायण कथा, निशामयध्वम्। तृतीय सर्गः किञ्चित् पठामः, पश्यामः कियत् पर्यन्तम्। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं। भवन्तः पठितुम् इच्छति चेत् पठन्तु, अहं तत्र किञ्चित् अर्थं विवरणं करोमि। इच्छन्ति काचित् पठितुम्? अस्तु, अहमेव पठामि तर्हि। श्रुत्वा वस्तु समग्रं तद् सम्यक् एव। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं व्यक्तम् अन्वेषते भूयः यद्वृत्तं तस्य धीमतः। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं व्यक्तम् अन्वेषते भूयः यद्वृत्तं तस्य धीमतः। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं व्यक्तम् अन्वेषते भूयः यद्वृत्तं तस्य धीमतः। इत्युक्ते धर्मात्मा वाल्मीकिः समग्रं तद्धर्मार्थसंहितं किं करोति? तद्धर्मार्थसंहितं समग्रं वस्तु इत्युक्ते रामकथा एव, वृत्तान्तं। श्रुत्वा एतत् सर्वं धीमतः इति अस्ति किल। धीमतः इत्युक्ते धीमान् शब्दस्य धीमतः, रामस्य इति अर्थः। वृत्तं, यत् वृत्तम् इति अत्र अस्ति। यत् वृत्तं व्यक्तं भूयः अन्वेषते। यथा स्पष्टं भवति तथा अन्वेषते। अन्वेषते इत्युक्ते दिव्यदृष्टिना पश्यति किल। भगवान् ब्रह्मा दिव्यदृष्टि ददाति किल। उपस्पृश्य उदकं सम्यक् मुनिः स्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेण अन्वेषते गतिम् इति। मुनिः किं करोति? उदकम् उपस्पृश्य प्राची इत्युक्ते दिशि, प्राची दिशि तत्र अग्रे दर्भम् इत्यादि संस्थाप्य
तत्र स्थित्वा इत्युक्ते तत्र उपविश्य कृताञ्जलिः धर्मेण रामस्य चरितं सम्यक् अन्वेषते इत्युक्ते दिव्यदृष्टिना सः सर्वं द्रष्टुम् आरम्भं करोति इति अस्ति। एवम् ईक्षणम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम्। नमो नमः। नमो नमः। धन्यवाद। नमो नमः महोदय। नमो नमः। धन्यवाद।